अभिवादये अहमस्मि गवीश द्विवेदी अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। भारत पाकिस्तान देशयोः संघर्षकाले दिल्ल्याम् उपवेशनानां क्रमः प्रवर्तमानः। परिवर्तमाने घटनाक्रमे प्रशासनस्य अस्ति दृष्टिः। प्रातः 10 वादने भवितुमर्हति भारतीयसेनायाः पत्रकारवार्ता। पाकिस्तान देशेन गतरात्रौ जम्मू, गुरदासपुर, जैसलमेर, बाड़मेर इत्येतेषु स्थानेषु कृतः 26 ड्रोन यन्त्रैः आक्रमणप्रयासः। भारतेन पाकिस्तानस्य आक्रमणयोजना विफलीकृता। सीमावर्तिषु क्षेत्रेषु सुरक्षाबलानि सञ्चेतितानि सन्ति। समग्र देशे 32 विमानपत्तनानि मे मासस्य 14 दिनाङ्कं यावत् नागरिकेभ्यः पिनद्धानि। यात्रायाः पूर्वम् अद्यतनं यात्राविवरणं ज्ञातुं यात्रिणः सन्ति परामृष्टाः। प्रधानमन्त्री नरेन्द्र मोदी शुक्रवासरे सशस्त्रबलानां दिग्गजानां गणेन सह मेलनं कृतवान्। प्रधानमन्त्री तावत् वर्तमानस्थितिम् आलक्ष्य विभिन्नेषु प्रकरणेषु दिग्गजैः सह व्यापकचर्चां कृतवान्। एतस्मिन् मेलनक्रमे पूर्ववर्तिनः वायुसेनाप्रमुखः, सेनाप्रमुखः, नौसेनाप्रमुखः अथ देशस्य सेवायै अहर्निशं रताः अन्ये दिग्गजाः सम्मिलिताः आसन्। बारामुल्लातः भुजपर्यन्तं नियन्त्रणरेखायां 26 स्थानेषु ड्रोन यन्त्राणि दृष्टिङ्गतानि। एतेषु नागरिकाणाम् अथ सैन्यबलानां केन्द्रेभ्यः सङ्कटपराणि यन्त्राणि अपि सम्मिलितानि सन्ति। बारामुल्ला, श्रीनगर, अवन्तिपोरा, नगरोटा, जम्मू, फिरोजपुर इत्येतेषु स्थानेषु ड्रोन यन्त्राणि अवलोकितानि। पठानकोट, फाजिल्का, लालगढ़ जट्टा, जैसलमेर, बाड़मेर, भुज, कुआरबेट, लाखी नाला इत्येतेषु अपि स्थानेषु ड्रोन इति नभोयन्त्राणि आसन्। एकेन शस्त्रयुतेन ड्रोन यन्त्रेण फिरोजपुर इत्यत्र नागरिकक्षेत्रमेकं लक्ष्यीकृत्य प्रहृतमासीत्। ड्रोन यन्त्राक्रमणे तावत् स्थानीयः परिवारः गभीररूपेण व्रणितः अस्ति। व्रणितानाम् उपचारः तत्र प्रवर्तमानः अस्ति। तत्रैव भारतीयसशस्त्रबलानि सर्वत्र दृष्टिं सन्धारयन्ति। अथ वायवीयाक्रमणानां समुचितम् उत्तरं ड्रोन यन्त्रयुतया आधुनिकप्रणाल्या एव प्रयच्छन्तः सन्ति। पाकिस्तान देशेन इतोपि एकवारं भारतीय सीमायां ड्रोन यन्त्राक्रमणपरं दुस्साहसं कृतम्। ह्यः अन्धकारे जाते सति पाकिस्तान देशेन जम्मू, सांबा, पठानकोट, गुरदासपुर, जैसलमेर, बाड़मेर इत्येतेषु स्थानेषु ड्रोन यन्त्रैः आक्रमणपरः प्रयासः कृतः। यद्यपि भारतीयसेनया पाकिस्तानस्य आक्रमणयोजना विफलीकृता, ड्रोन यन्त्राक्रमणे तावत् क्षतेः सूचना नास्ति। भारतस्य विदेशमन्त्री डॉक्टर एस जयशंकरः नॉर्वे देशस्य विदेशमन्त्रिणा एस्पेन् बार्थ ईडे इत्येतेन सह वार्तां कृतवान्। एक्स इत्येतेन सामाजिकान्तर्जालपटलेन ज्ञातं यत् विदेशमन्त्री डॉक्टर एस जयशंकरः नॉर्वे देशस्य विदेशमन्त्रिणा एस्पेन् बार्थ ईडे इत्येतेन सह वार्ताम् अकरोत्। अत्रावसरे मन्त्रिद्वयम् आतङ्कवादं सम्मुखीकर्तुं भारतस्य सन्तुलितप्रतिक्रियाम् आलक्ष्य चर्चां कृतवत्। विदेशमन्त्री डॉक्टर एस जयशंकरः नवदिल्ल्यां यूरोप दिवस समारोहे सहभागं कृतवान्। तेन भारत यूरोपीय देशानां मध्ये वर्धमानां सहभागिताम् आलक्ष्य स्वविचाराः प्रकटिताः। असौ अस्य वर्षस्य फेब्रुवरी मासे यूरोपीय आयोगस्य अध्यक्षायाः उर्सुला वॉन डेर् लेयन् इत्येतस्याः ऐतिहासिकयात्रायाः उल्लेखम् अपि कृतवान्। तेन उक्तं यत् एषा यात्रा भारतस्य यूरोपीयसङ्घस्य च मध्ये सम्बन्धान् दृढीकुर्यात् अथ पारस्परिकसहयोगस्य मार्गः अपि अनया यात्रया प्रशस्तः स्यात्। India's long-standing relationship with European nations is today poised to ascend a higher level. The visit of the EU College of Commissioners
led by President Ursula von der Leyen herself in February 2025, was truly a milestone in our times. It has connected key policymakers in a comprehensive way, allowing us to forge ahead in our shared quest to deepen our partnership. आतंकवादः कथमपि न सहिष्यते इत्येतं विषयं प्रतिपादितवान् डॉक्टर एस जयशंकरः। आतंकवादं सम्मुखीकर्तुं ये देशाः भारतार्थं सहयोगं यच्छन्ति, सहयोगं कुर्वन्ति, तेभ्यः आभारः अपि विदेशमन्त्रिणा तत्र प्रकटितः। We are gathered today at a time when India is firmly confronting the challenge of terrorism. We believe that this is a shared threat for which there must be zero tolerance. I thank all those who have expressed solidarity with us and recognize the need for a resolute response. सामाजिकान्तर्जालपटलेषु जयपुरस्थिते विमानपत्तने विस्फोटपराणि चलच्चित्राणि प्रसार्यमाणानि आसन्। एतदालक्ष्य जयपुरस्य जनपदाधिकारी स्पष्टं कृतवान्। तेन एक्स इत्येतस्मिन् सामाजिकान्तर्जालपटले लिखितं यत् एषा वार्ता मिथ्या भ्रमपरा च अस्ति। अथ जयपुरस्य विमानपत्तनं पूर्णरूपेण सुरक्षितम् अस्ति। केन्द्रप्रशासनस्य पत्रसूचनाकार्यालयस्य तथ्यसत्यापनदलेन एतत् प्रकरणं मिथ्यात्वेन संसूचितम् अस्ति। एकया नैज जनसञ्चारवाहिन्या कथितं यत् मुम्बई दिल्ली वायुमार्गे सेवाः अस्थायीरूपेण स्थगिताः सन्ति। केन्द्रप्रशासनस्य पत्रसूचनाकार्यालयस्य तथ्यसत्यापनदलेन एतत् प्रकरणं मिथ्यात्वेन सूचितम्। पत्रसूचनाकार्यालयस्य अनुसारं भारतीयविमानपत्तनप्राधिकरणेन मुम्बई दिल्ली वायुमार्गस्य 25 संख्याकानि क्षेत्राणि पिनद्धानि इति। जनसञ्चारमाध्यमेषु इतोपि भारतीयस्थात्रस्य नष्टीकरणपरा भ्रमपरा वार्ता प्रसार्यमाणा अस्ति। केन्द्रप्रशासनस्य पत्रसूचनाकार्यालयस्य तथ्यसत्यापनदलेन एतत् प्रकरणमपि मिथ्यात्वेन संसूचितम्। भारतस्य प्रत्युत्तरेण पाकिस्ताने ऊहापोहस्य स्थितिः समुत्पन्ना अस्ति। एकमेव प्रकरणमालक्ष्य पाकिस्तानस्य सैन्याधिकारिणां नेतृणां च भिन्नवक्तव्यैः एषा ऊहापोहस्थितिः समक्षम् आयाति। Pakistan Armed Forces, being in a high state of alert and vigilance, have so far neutralized 12 Harap drones at various locations. These locations are Lahore, Gujranwala, Chakwal, Rawalpindi, Attak, Bahawalpur, Miano, Chor, and near Karachi. You can see on the screen some of the parts of the debris of these neutralized drones. The debris and the neutralized drones and the drones that have been forced to be on the ground, that is being collected from multiple locations in Pakistan. एतस्मिन्नेव विषये पाकिस्तानदेशस्य रक्षामन्त्री ख्वाजा आसिफः वस्तुस्थितिं तत्र गोपयन् अस्ति। असौ संसदः सदस्यान् मिथ्या कथनं प्रतिपादयन् अस्ति। कल का जो ड्रोन हमला हुआ वो ड्रोन हमला बेसिकली हमारी जो लोकेशंस हैं उसको डिटेक्ट करने के लिए जो है किया गया। एक टेक्निकल चीज़ है जिसको मैं उस तरह एक्सप्लेन नहीं कर सकता, और इसलिए उनको इंटरसेप्ट ना किया गया ताकि हमारी लोकेशंस जो हैं वो लीक ना हो या वो लोकेट ना हो। पाकिस्तानस्य रक्षामन्त्री तावत् एकस्यै नैज जनसञ्चारवाहिन्यै वक्तव्यं प्रदत्तवान् यत् भारतं पाकिस्ताने प्रवेशं प्राप्तुं स्टेल्थ इति प्रविधेः ड्रोन यन्त्राणां प्रयोगं कृतवत्, परं पाकिस्तानस्य सेनया सर्वाणि ड्रोन यन्त्राणि नष्टानि इत्यसौ उक्तवान्। जब ये हैरप ड्रोन्स पाकिस्तान आए हैं और एक्सप्लोजिव से लदे हुए आए हैं तो हमने इनको बॉर्डर्स के ही ऊपर क्यों नहीं इंटरसेप्ट कर लिया? ये कैसे इतनी देर तक पाकिस्तान की एयर स्पेस में गर्दिश करते रहे और अपने टारगेट? मुझे सुबह से चांस नहीं मिला, लेकिन ये 35,000 फीट की बुलंदी पे आए हैं और कोई इनमें डेफिनेटली कोई ऐसी टेक्नोलॉजी जरूर थी
कि इनका जो है जिस तरह वो स्टेल्थ एक जहाज है उस किस्म का कोई है कि ये इधर तक आ गए, लेकिन अल्टीमेटली कोई भी बच के नहीं गया, सारे दे ऑल बिन लेवल्ड एंड डाउन। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।